सर्वान्निन्दुतमे गृहाद् गन्धद्वारान् दुराधर्षान् नित्यपुष्टाङ्गरेशिनीम् ईश्वरीं सर्वभूतानां दामिहोपह्वये श्रियम् मनसः काममाकोतिं वाचः सत्यमजेमहे पशूनां रूपमन्यस्य मयि श्रीश्रियदाम्यजः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वाचय मे कुले मातरं पद्ममालिनीम् आपश्रयन्तु स्निग्धानि अपानाय स्वाहा ज्ञानाय स्वाहा ॐ गानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे नमः मध्ये मध्ये पाणियं समर्पयामि उत्तराबोधनं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि ताम्बूलं समर्पयामि कर्पूरमङ्गलनीराजनदीपं सन्दर्शयामि पूर्णं दधाति मधुव्यसानीति एकदा ब्रह्मणमुपहरति एकदैव इदमानायुस्तेजोदधाति कल्याणनिधने निधरेऽर्थिना श्रीवेङ्कटनिवासाय श्रीनिवासाय मह्मीं प्रियदखीं देवीं नमाम्यच्युतवल्लभा ॐ या फलिनीर्या अफला पुष्पायाश्च पुष्पिणी बृहस्पतिप्रदोदासा नो मुञ्जन्द्वगोहदः तद्विष्णोः परमं पदगों तदा पश्यन्ति सूरयः दिवि वचक्षुरा दधो तद्विप्रासो विपन्यवो जागृवां सस्यमिन्धरे विष्णोर्यः परमं पदम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरयलस्वजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तामावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानः अश्वपूर्वान्नथमध्यां हस्तिनादप्रबोधिनी श्रियं देवीमुपक्वये श्रीर्मा देवी जुहतां कां सोऽस्मितां हिरण्यप्राकारमात्रां जलन्दीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रिया मनसः काममाकोतिं वाचः सत्यमशेमहे पशूनां रूपमन्यस्य मयि श्रीश्रियदां यजः कर्दमेन प्रजा भूतं ध्रुवं ते राजावरुणो ध्रुवं देवो बृहस्पतिः ध्रुवं ध इन्द्रस्य राष्ट्रो धारयतां ध्रुवं ध्रुवं ध्रुवेण हविषा कस्मै देवाधिब्रुवन् अयं च ब्रह्मणस्पतिः मुहूर्तस्तु मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणामत्यन्तानुकूल्यता फलसिद्धिरस्तु तथास्तु कैमरा जानते हैं तुम्हारे लिए कितने